देख कर मैंने उनके ना कॉपी द मास्टर ब्रांड चुन ली थी लिखित मस्ती किंचित उपरी, किंचित उपरी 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 सूची में उपरी नहीं तो ना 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 क्रोमधी घटित तो हाँ सूच तत्र कॉपी द मास्टर ब्रांड चुन ली थी लिखित मस्ती खलु डिस्क्रिप्शन तह दह सूची मध्य आकर्षित हो किंचित दह इतोपि किंचित हाँ पर्याप्त हाँ तदेव तस्य वाम पार्श्वे चेक बॉक्स अस्ति तद अनचेक करो तो अत्र नास्ति तु अनचेक कॉपी द किमर्थम्? मास्टर ब्रांड चुन ली थी लिखित मस्ती वा आम् हाँ तस्य वाम पार्श्वे चेक बॉक्स अस्ति ओ एवम् अस्तु हाँ अस्तु अनचेक करो तो क्रिएट फोर्क इति करो तो किम् क्रिएट फोर क्रिएट कृतम्? फोर्क क्रिएट फोर्क हाँ समीचीनं तत्र आम् अधुना भवती किं करोतु एतत् प्राप्तम् अस्तु फैल् एक्स्प्लोरर् इत्यस्मिन् गच्छतु अत्रैव अस्ति वा? न फैल् एक्स्प्लोरर् इत्युक्ते भवत्याः सङ्गणके मै कम्प्यूटर् इति किं किमपि आगच्छति सी ड्रैव् इति आगच्छति तत् एवमेवम् किं फैल् एक्स्प्लोरर् नाम किं करोमि? अत्र भवत्याः केवलं सी ड्रैव् अस्ति इति दृश्यते तस्मिन् 378 GB फ्री अस्ति अस्तु समीचीनं तर्हि भवती किं करोतु डाक्युमेंट्स् इत्यत्र गच्छतु हा अत्र न्यू फोल्डर् सृजतु न्यू फोल्डर् गिट् हब् इति सृजतु क्रिएट करोमि हा करोतु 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 हाँ एंटर करो तो एंटर आमाभवत्। कुत्र गतम ना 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 उपरी उपरी गठे तो ना अधुना एव गतवती कुत्र तक्षणम्। अस्तु अत्र आम् राइट क्लिक करो तो शो मोर ऑप्शंस इति करो तो गिट बैश हियर इति करो तो कृतवती। हाँ क्षणम क्षणम तिष्ठतु इदानीम् अहं भवत्यै कांश्चन सन्देशान् प्रेषयामि तत् एकैकशः अत्र कापि कृत्वा पेस्ट् करणीयम् अस्तु क्षणम् प्रेषितं टेलिग्राम् द्वारा एकैकां पङ्क्तिं कापि कृत्य अत्र पेस्ट् कृत्वा एण्टर् इति करणीयम् एकमेकं कृत्वा इतोपि अधः इतोपि अधः आगमाः कण्टेण्ट् इति यावत् कापि करोतु समीचीनं कापि करोतु तत्र पेस्ट् करोतु न तत्र न तत्र न तत्र न इदानीं टर्मिनल् उद्घाटितमस्ति खलु कुत्र गतं तत् तदेव तत्र पेस्ट् करोतु एंटर करो तो
एतत् भवति वा? भवति भवति प्रतिक्षणीयम्। अस्तु, आटम् इति उद्घाटयतु। लिंक एंड सॉफ्टवेयर के लिंक उद्घाटन आटम् आटम् कार्यं करोति खलु, तावत् आटम् उद्घाटयतु इति। समीचीनं, बहु समीचीनम्। इदानीं एतद् शो वेल्कम् गैड् इति अन्चेक् करोतु। अधः अधः शो वेल्कम् गैड् वेन् ओपनिङ्ग् इति मम पार्श्वे मम पार्श्वे मम पार्श्वे अञ्चे अस्तु। इदानीं सूचीम् उपरि नयतु। इतोपि उपरि नयतु, वेल्कम् इति अस्ति खलु, तस्य उपरि नयतु। उपरि वेल्कम् इति अस्ति, तत्र इन्टु क्रास् आगतं पार्श्वे दक्षिणपार्श्वे, तस्य उपरि नुदतु, पिदधातु। आम् पिदधातु, यस् सेण्ड् मै यूसेज् डेटा इति प्रेषयतु। पुनः वेल्कम् गैड् इत्यत्र गच्छतु, एतदपि पिदधातु। समीचीनम्। इदानीं तत्र एतद् गिट् बेश् इत्यत्र पुनः गच्छतु, तस्य कार्यं समाप्तं वा इति पश्यामः। अधः सूचीम् अधः आकर्षतु सम्पूर्णतया अधः। आटम् इति इत्यस्य चिह्नम् अस्ति खलु, तस्य वामपार्श्वे अधः अधः सम्पूर्णतया अधः सूचीम् अधः सूचीं नयतु अधः अन्यत् किं समीचीनम्। अस्य कार्यं समाप्तं, तर्हि टेलिग्राम् इत्यत्र गच्छतु। पुनः अग्रिमपङ्क्तिं गृहीत्वा तत्र पेस्ट् करोतु, एण्टर् करोतु। अस्तु, अग्रिमपङ्क्तिमपि स्थापयतु तथैव। मिलित्वा एकम् अत्र पूरयन्तु, तत्र यावत् तत्र यावत् एतत् किम्? ओ गिट् पुल् अप् स्ट्रीम् कण्टेण्ट् इति कृतं वा? अस्तु अस्तु, समीचीनं। किमपि एतद् अनिरीक्षितम्। अस्तु, भवतु नाम चिन्ता नास्ति। सम्यक् नास्ति वा? सम्यक् इव दृश्यते। ओहोहो,
ना, सम्यक नास्ति, सम्यक नास्ति। दोषम् अत्र पर्यन्तं कंट्रोल सी कर दो, कंट्रोल सी, किं कंट्रोल सी, करोमि तर्हि? कंट्रोल सी, कंट्रोल सी इति नोदतु, कंट्रोल सी, एंटर। आम् कृतवती। ओ अस्तु, किम् एतत् चलति? ओहो, सी डी डॉट डॉट, अस्तु। भवती किं कृतवती? कापि करणसमये दोषं कृतवती। एकां पङ्क्तिं कापि करणस्य स्थाने एवम्? पूर्णं सन्देशं कापि कृत्वा तत्र पेस्ट् कृतवती। सैव समस्या जाता। अस्तु, इदानीं पुनः अस्तु अस्तु, किं करोतु, सी डी, भवान् उक्तवान् एतत् पर्यन्तं हा, तत्पर्यन्तं गिट् किं करोमि? पङ्क्तेः आरभ्य गिट् रिमोट् ऐड अप् स्ट्रीम् HTTPS इत्यादि कापि कृत्वा प्रेषित् करोतु इति उक्तं मया। तदारभ्य एव एतत् पर्यन्तं कृतवती परन्तु अत्र किं महोदय, कृतम् अभवत्, गेट रिमोट् सर्वाः दत्ताः। पङ्क्तयः आदिमपङ्क्तेः आरभ्य सी डी डाट् डाट् यावत् कापि अभवत् तत्र पेस्ट् अभवत्। अस्तु, भवतु नाम, इदानीं किं करोतु, पुनः टेलिग्राम् कर। एवं परन्तु हा, किं करोमि? तत्र गच्छतु, तत्र गत्वा सी डी आगमः कण्टेण्ट् इति कापि कृत्वा पुनः पेस्ट् करोतु। केवलमेतत् न, अथवा किं करोतु, अत्रैव भवतु, अप् एरो नुदतु एकवारं। न न न, अप् एरो नुदतु, उपरि स्क्राल् करोतु इति नोक्तम्, अप् एरो नुदतु, तत्र क्लिक् करोतु, अग्रे कुत्रचित् अपि क्लिक् करोतु। अत्रैव क्लिक् करोतु, करोतु, कृतं वा? अत्र अस्ति। चिन्ता नास्ति, चिन्ता नास्ति, करोतु, क्लिक् करोतु। अस्तु, अप् एरो इति नुदतु, अप् एरो। ओ, किमपि न भवति अप्रेरम् वा? अस्तु, भवतु नाम, तर्हि पुनः न टेलिग्राम् इत्यत्र भवति। गच्छतु। अप् एरो नुदितुं ज्ञातवती खलु, भवत्याः कीबोर्ड् मध्ये अप् एरो न अस्ति। महोदय, अस्तु, कीबोर्ड् मध्ये अप् एरो अस्ति खलु, तद् नुदतु। एवं इतोपि एकवारं नुदतु, इतोपि एकवारम्, इतोपि एकवारम्। इतोपि एण्टर्। पुनः चतुर्वारम् अपेरो नुदतु। तिष्ठतु, तिष्ठतु, एकवारं डौन् एरो नुदतु, एण्टर् करोतु। प्रतीक्षामि। अस्तु, समीचीनं, सर्वं सम्यक् अस्ति इति दृश्यते। एतत् पिधातुं शक्नोति अत्र, पिदधातु, एतद् गवाक्षम्। आटम् इत्यत्र गच्छतु। अस्तु, आड् फोल्डर्स् इत्यस्य उपरि नुदतु वामपार्श्वे। गिट् हब् इति इत्यस्य उपरि एकवारमेव क्लिक् करोतु। सिलेक्ट् फोल्डर्, समीचीनम्। सिलेक्ट करोमि। आमां, करोतु, करोतु, करोतु। समीचीनम्। अस्तु, एतावत् अस्माभिः आवाभ्यां किं कृतम् इत्युक्ते, भवत्याः सङ्गणके परिष्करणीयाः सञ्चिकाः आनीताः। अस्तु वा? इदानीं किं परिष्करणीयम् इति दर्शयामि भवत्यै। आटम् इति अस्ति खलु, तद् मेक्सिमैस् करोतु। किं पुनः वदतु? एतद् गवाक्षं मेक्सिमैस् करोतु। मेक्सिमैस् इत्युक्ते जानाति खलु? तदेव, तदेव। इदानीम् आगमः कण्टेण्ट् इति वामपार्श्वे दृश्यते, तस्य उपरि नुदतु। इदानीम् आर्यः इति भवति अधः, तस्य उपरि नुदतु। हिन्दुयिसम् इत्यस्य उपरि नुदतु। ब्राञ्चेस् इत्यस्य उपरि नुदतु। ततः वैष्णवः इत्यस्य उपरि नुदतु। श्रीसम्प्रदायः इत्यत्र नुदतु। अस्तु,
तदनन्तरं क्रिया इत्यस्य उपरि नुदतु। अस्तु, अत्र रङ्गरामानुजः इत्यस्य उपरि नुदतु। समीचीनम्। इदानीं लघ्वाह्निकं डाट् एम् डि इति अस्ति, तस्य उपरि नुदतु। अतः अधः अधः तदेव तदेव तत् समीचीनम्। इदानीं पश्यतु, अत्र कश्चन पाठो वर्तते, एषः परिष्करणीयः। किं दृष्ट्वा परिष्करणीयः इत्युक्ते, भवत्याः ईमेल् मध्ये मया पूर्वं प्रेषितं, तद् पुनः टेलिग्राम् द्वारा प्रेषयिष्यामि। क्षणम्। अस्तु, टेलिग्राम् द्वारा प्रेषितं सन्देशं पठतु आदौ। ओ क्षणं क्षणं, न प्रेषितम्, ओ अधुना प्रेषयामि। तदुद्घाटयतु। तस्मात् पूर्वं टेलिग्राम् मध्ये गच्छतु भवती, टेलिग्राम् मध्ये गच्छतु। तत्र पठतु मया कः सन्देशः प्रेषितः इति दृष्ट्वा, षष्ठपृष्ठे उत्तरीयेण शिर आवेष्ट्य इति यावन् मयैव शोधितम् ईक्षताम्, तयैव रीत्या शिष्टः पाठः शोधनीयः पुस्तके पञ्चत्रिंशत्तमं पृष्ठं यावत्। एतावत् आरम्भिकं कार्यम्। अस्तु वा, अत्र पुनः क्रोम् इत्यत्र गच्छतु। एतत् इमं पाठं दृष्ट्वा, अत्र पेज् नम्बर् सम्यक् नास्ति, किञ्चित् पृष्ठतः गन्तव्यं, लघ्वाहिनी बेक् तादृशं। तिष्ठतु तिष्ठतु तिष्ठतु, एतत् किञ्चित् तत्र अधः फुल् स्क्रीन् कर्तुम् अवकाशः अस्ति, तत् करोतु। भवती न जानाति वा? अस्तु, तत्र सिङ्गल् पेज् करोतु, सिङ्गल् पेज् करोतु, वन् पेज् व्यू, तद् नुदतु। समीचीनम्, अधः गच्छतु। अधः गन्तुं जानाति वा? पेज् डौन् डौन् एरो, तदपि कार्यं करोति, मौस् द्वारा अपि स्क्राल् कर्तुं शक्नोति। अधः गच्छतु, गच्छामि पुनः। इतोपि गच्छतु गच्छतु गच्छतु, उपरि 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 किञ्चित्, क्षम्यताम्, उपरि गच्छतु। क्षणं क्षणं तिष्ठतु। पुनः आटम् इत्यत्र गच्छतु, मया कदा यावत् शोधितमिति द्रष्टव्यम्। अस्तु, अधः गच्छतु। तद् लघ्वाहनिकमेव खलु, आं लघ्वाहनिकम्। अस्तु, अधः गच्छतु, योगनिद्रान्तः, तदनन्तरम् अधः गच्छतु, इतोपि अधः गच्छतु, अभिगमनम्। अस्तु, इतोपि अधः गच्छतु, अधः, इतोपि अधः, इतोपि अधः, इतोपि अधः, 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 तिष्ठतु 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 तिष्ठतु, किञ्चिदुपरि गच्छतु, इतोपि उपरि, इतोपि उपरि, अत्र पश्यतु, तिष्ठतु तिष्ठतु, उत्तरीयेण शिर आवेष्ट्य इति त्रिषष्ट्यधिकशततमपङ्क्तौ लिखितमस्ति, दृश्यते वा? तत्र यावत् पाठः मया शोधितः। अस्तु वा, तत् आरभ्य अन्तिम, अत्र अस्यां सञ्चिकायाम् अन्तिमपङ्क्तिं यावत् यः पाठो वर्तते, सः पाठः शोधनीयः। नाम टङ्कनदोषाः ये सन्ति, बहवस्सन्ति टङ्कनदोषाः, ते निवारणीयाः। तत्र पी डी एफ् दृष्ट्वा भवती निवारयितुम् अर्हति। परन्तु महोदय, पी डी एफ् एकत्र मिलित्वा ओपेन् भवति वा? तद् डौन्लोड् कर्तुं शक्नोति भवती, इच्छति चेत् डौन्लोड् कर्तुं शक्नोति। भवत्याः भवत्याः डौन्लोड् कृत्वा एकमेकम् आगच्छति न तत्? क्षम्यतां, नावगतं, पुनर्वदतु।
नावगतम। अहं वदामि किम् एतत् तु शोधनं करोमि, एतत् हाँ पत्रे यत् अस्ति हाँ तो पुनः तत् पश्यामि, कथं पश्यामि, एकमेकं कृत्वा यदि भवति तर्हि तु न भवति न, एकमेकं कृत्वा मिलित्वा इत्युक्ते नावगतम्। अहं वदामि एतस्य पार्श्वे तत् पत्रमपि आगच्छति वा न। तादृशम्। अस्तु अस्तु अस्तु। अस्तु। एवं भवति तया, तादृशं कर्तुं एवं शक्नोति। कृत्वा न चेत् तु कथं भवति। सत्यं सत्यम्, एवं कर्तुं शक्नोति भवती, तत्र चिन्ता नास्ति। किं करोतु भवती, एवं स्थापयितुं शक्नोति, अन्यथा PDF डौन्लोड् कृत्वा उद्घाटयति चेत् तदपि शक्यम्। एवं एवं पर्याप्तं वा? तत् भवति। आम् आम् इदानीं वामपार्श्वे भवत्याः सूचीम् आनयतु, इतोपि दर्शयामि भवती। वामपार्श्वे सूचीम् आनयतु, तत्र क्रोम् मध्ये सूचीम् आनयतु, क्रोम् मध्ये सूचीम् आनयतु, क्रोम् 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 पार्श्वे, वामपार्श्वे सूचीं, न न न सम्यक् अस्ति, सूचीम् आनयतु, केवलं सूचीम् आनयतु, सूचीं वाम उपरि अत्र नयतु, उपरि नयतु, व्यूएबल् फैल्स् इति अस्ति उपरि, उपरि व्यूएबल् फैल्स् इति अस्ति, पश्यतु, इतोपि उपरि नयतु सूचीं, न इतोपि गच्छति तत् इतोपि गच्छति एव, पश्यतु उपरि गच्छति, सूची इतोपि उपरि न क्षम्यतां, गच्छति वा? न न उपरि गच्छति एवं वा। गतं खलु, तत्र दक्षिणपार्श्वे किञ्चित् आकर्षतु, A to Z इति अस्ति, तद् नुदतु, न तद् न तद् न तद् न, तस्य दक्षिणपार्श्वे एकम् एरो अस्ति, तद् नुदतु, इदानीम् इतोपि बृहत् जातम्, इदानीं सिङ्गल् पेज् इति करोतु, अधः सिङ्गल् पेज् करोतु, इदानीम् इतोपि तत्र ज़ूम् इन् करोतु, इदानीं सुखेन भवती द्रष्टुं शक्नोति, खलु? अस्तु अपरोपि अपरोपि विचारो अस्ति, यदि भवती इच्छति, भवत्याः सकाशे टाब्लेट् इति अस्ति वा, टाब्लेट् अथवा अन्यत् मानिटर् अस्ति वा? नास्ति नास्ति। ओ अस्तु, भवती बङ्गदेशे वसति खलु, कोल्कतातः बहु दूरे अस्ति वा? किञ्चित् दूरमेव, मुर्शिदाबाद् नाम एकं जिला अस्ति, तत्रैव अहमेव नाम शृणोमि। होरद्वयं भवति वा तत्र गन्तुं, कोल्कता गन्तुं? इदानीं तु न गच्छामि, प्रायः शुक्रवासरे वा शनिवासरे गमिष्यामि एवं एवं निश्चितम्। तत्र अपरोपि विकल्पो अस्ति, यदि भवती इच्छति, भवत्याः कार्यानुकूलं कल्पयितुं शक्नोति, कथम् इति चेत्, एकं 24-inch मानिटर् सेकेण्ड् ह्याण्ड् क्रीत्वा, किमपि 4,500 किमपि भवति, तत् भवत्याः लेप्टाप् मध्ये कनेक्ट् करोति चेत् एकत्र बहु विशालरीत्या PDF द्रष्टुं शक्नोति, अन्यत्र एतद् आटम् उद्घाट्य कार्यं कर्तुं शक्नोति, तद् भवती इच्छति चेत् तथापि कर्तुं शक्नोति। अधुना तु तत् न भवति भवति भवतु भवतु, चिन्ता नास्ति, भवती पश्यतु, यथा आनुकूल्यं करोतु, एवमेव कार्यं साधयामि इति चेत् चिन्ता नास्ति, अस्तु वा? अस्तु आम्, सम्यक्। परन्तु एतत् महोदय कथम्, अद्य तु भवान् उक्तवान् परन्तु अनन्तरं कथं प्राप्स्यामि, एतत् सर्वं यत् लिस्ट् अस्ति न, गीतः कुत्र कुत्र चिन्ता गत्वा नास्ति, एतत् प्राप्स्यामि, एतद् यत्किञ्चित् दर्शितं भवान् तस्य एकं लिङ्क् भवत्यै प्रेषितवान्, प्रेषयतु, अस्तु हा वा? तत् पश्यामि। तत् पश्यतु। इदानीं सद्यः कथं परिवर्तनानि करणीयानि इति पश्यामः। सद्यस्तु दशनिमेषेषु एतद् ज़ूम् टैम् लिमिट् अस्ति खलु, तद् समाप्तं भवति, अतः पुनः मीटिङ्ग् प्रवेष्टव्यं भवति, तस्मात् पूर्वं वक्तुं प्रैतिषे। अत्र भवती किमपि अस्तु परिवर्तनं करोतु, एतद् सञ्चिकाः यदा यदा परिवर्तयति, प्रतिदिनम् एकवारं वा मह्यं यत्किञ्चित् परिवर्तितं तद् मह्यं प्रेषणीयं, परिवर्तितसञ्चिका कथं प्रेषणीयम् इति वदामि, अस्तु अस्तु वा? आम् आम् इदानीं भवती किमपि परिवर्तनं करोतु, तत्र सप्तषष्ट्यधिकशततमपङ्क्तौ किमपि अनपेक्षिताक्षराणि सन्ति, निष्कासयतु, 167 इतः इति, लैन् नम्बर् 167, सप्तषष्टि, 67 आम् निष्कासयतु, डिलीट्। इदानीं पश्यतु, उपरि लघ्वाह्निकं .md इति लिखितमस्ति, दृश्यते वा उपरि, सर्वस्मात् उपरि?
हा तत्र तस्य पार्श्वे एकं ब्लू डाट् आसीत्। तस्य अर्थः किमपि भवत्या परिवर्तनं कृतं परन्तु सेव् न कृतम् इति। सेव् कर्तुं जानाति वा? कण्ट्रोलेस् न इतः कथं करोमि कण्ट्रोलेस् करोतु। कण्ट्रोलेस् करोति चेत् कण्ट्रोलेस्। एवम्? इदानीं तत् ब्लू डाट् गतं। तस्य अर्थः भवत्याः सङ्गणके भवत्याः कृतं परिवर्तनं रक्षितम् अस्ति इति। इदानीं अस्तु. तद् मह्यं कथं प्रेषयेत् इति पश्यामः। तस्मात् पूर्वं तद् वदिष्यामि, पश्चात् वदिष्यामि। अत्र कश्चन क्रमो वर्तते यद् भवत्या ज्ञातव्यं। भिन्नभिन्न पाराग्राफ्स् भवन्ति खलु, पाराग्राफ् इति अवगच्छति भवती। उपरि नयतु, उपरि स्क्राल् करोतु, किञ्चित् दर्शयामि। पश्यतु, क्षणं तिष्ठतु, अत्र पश्यतु। एवं वस्त्रखण्डेन शिरस्संमृज्य खण्डं प्रक्षाल्य तेन अङ्गं संमृज्य इति एकं पाराग्राफ् इति चिन्तयामः। तदनन्तरं हस्तौ प्रक्षाल्य इत्यारभ्य अन्यत् पाराग्राफ् प्रारभते इति चिन्तयामः। अस्तु वा? तयोर्मध्ये एकां रिक्तपङ्क्तिं स्थापयामः। उदाहरणार्थं लैन् नम्बर् 150, रिक्तपङ्क्तिः। भिन्नभिन्न अस्तु पाराग्राफ् अस्ति चेत् एवं रिक्तपङ्क्तिं स्थापयति भवती। अस्तु अस्तु वा? अपि च किमपि कोटेशन् अस्ति इति चिन्तयतु। उदाहरणार्थं लैन् नम्बर् 157, 57 अधिकशतं पश्यतु। आवहन्ति वितन्वाना कुर्वाणा चिरमात्मनः वासांसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह इति किमपि तत्र लिखितमस्ति। इति उच्चार्य इति लैन् नम्बर् 161 इति अस्ति। अतः एतत् कोटेशन् अस्ति। कोटेशन् यदा यदा अस्ति तर्हि एकं विशिष्टं चिह्नं स्थापनीयम्। उदाहरणार्थं लैन् नम्बर् 157 इत्यस्य आदौ एकं चिह्नमस्ति, एङ्गल् ब्राकेट् इति वदामः। यत्र यत्र कोटेशन् अस्ति तादृशं चिह्नं स्थापनीयम्। अपि च कोटेशन् प्रारम्भे अपि च कोटेशन् अन्ते रिक्तपङ्क्ति स्थापनीया। अस्तु. अस्तु वा? उपरि अन्यानि अपि उदाहरणानि सन्ति, पश्यामः। उपरि गच्छतु, उपरि उपरि, इतोपि उपरि। पश्यतु, तत्र अपरः श्लोकः अस्ति। ओं नम लैन् नम्बर् 119, 119। अस्तु. ओं नमोस्तु प्रियदत्तायै तुभ्यं देवि वसुन्धरे, त्वं माता सर्वलोकानां पादन्यासं कृमस्व मे इति श्लोकः। तदपि उद्धरणम् एवं वदति इति, इट्स् अ कोटेशन्। अतः उद्धृतं श्लोकम् एवं एकम् एङ्गल् ब्राकेट् इत्यादिकं स्थापयित्वा भिन्नरीत्या तद् दर्शयति। तद् स्थापनीयं भवति। यत्र यत्र कोटेशन् अस्ति, मूले तु तथा न दृश्येत, एवं इण्डेन्टेशन् किमपि दृश्येत, तदत्र न कर्तुम् इच्छामः। अत्र एवम् एङ्गल् ब्राकेट् इति स्थापयामः। स्पष्टं खलु? अस्तु. अस्तु। अपि च इदानीं तु अपरोपि विचारः, एतद् लैन् नम्बर् 119 इति पश्यतु, किं पश्यति 1? 119, अस्तु. तत्र क्लिक् करोतु, प्रियदत्तायै अस्य उपरि क्लिक् करोतु। अत्र अन्ते अन्ते, इदानीं पश्यतु, अन्ते स्पेस् द्वयम् अस्ति। रैट् आरो नुदतु, रैट् आरो द्विवारं नुदतु। कीबोर्ड् मध्ये रैट् आरो अस्ति खलु, तद्द्विवारं नुदतु। पश्यतु, स्पेस् द्वयम् अस्ति। यत्र पङ्क्तेः अन्ते, उदाहरणार्थं श्लोकपादस्य अन्ते नूतनपङ्क्तिः प्रारभामहे इति चिन्तयतु, तर्हि तस्य पङ्क्तेः अन्ते स्पेस् द्वयं स्थापनीयम्। अस्तु वा? अस्तु. एकस्मिन्नेव पाराग्राफ् मध्ये बहवः लैन्स् स्युः, तदा समान पाराग्राफ् मध्ये यदा भिन्न लैन् प्रारब्धव्यं तत्र स्पेस् द्वयं स्थापनीयं, तावदेव। अस्तु. अस्तु वा? इदानीं किं करोमि, एतावत् किमुक्तं भवत्यै कथं सम्पादनं करणीयम् इति भवत्यै सूचितम्, एतानि परिवर्तनानि कथं प्रेषणीयानि इति अग्रिमभागे वदामि। अतः एतद् ज़ूम् मीटिङ्ग् टैम् औट् भवति खलु, 40 मिनिट्स् एव कर्तुं शक्यते एकवारम् इति। अतः अस्तु. सद्यः अहं मीटिङ्ग् एण्ड् करोमि,
तदनन्तरम् अनुक्षणमेव पुनः प्रारभे, भवती पुनः तत्रैव टेलिग्राम् द्वारा मीटिङ्ग् सङ्केतः प्रेषितः खलु, तदेव प्रयुज्य पुनः प्रविश तत्र अग्रिमभागं उक्त्वा विरमामि, अस्तु वा? अस्तु महोदय, कदा भविष्यति पुनः? इदानीमेव मीटिङ्ग् एण्ड् करोमि, एतत् अहं कट् कृत्वा पुनः, कट् कृत्वा पुनः प्रारभे, भवती अस्तु अनुक्षणमेव पुनः प्रवेष्टुं प्रयततां टेलिग्राम् द्वारा, अस्तु वा? आमाम् अस्तु। सद्यः